श्रीमन्महागणाधिपतये नमः। इष्टदेवताभ्यो नमः। कुलदेवताभ्यो नमः। ग्रामदेवताभ्यो नमः। स्थानदेवताभ्यो नमः। वास्तुदेवताभ्यो नमः। वाणी हिरण्यगर्भाभ्यां नमः। श्री लक्ष्मीनारायणाभ्यां नमः। श्री उमा महेश्वराभ्यां नमः। माता पितृ चरणकमलेभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमो नमः। एतत्कर्म प्रधान देवताभ्यो नमः। अविघ्नमस्तु। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लंबोदरश्च विकटो विघ्ननाशो गणाधिपः धूम्रकेतुर्गणाध्यक्षो भालचंद्रो गजाननः द्वादशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्तस्य न जायते। शुक्लांबरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अभीप्सितार्थसिद्धर्थं पूजितो यः सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। सर्वमंगलमांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते। सर्वदा सर्वकार्येषु नास्ति तेषां मंगलं येषां हृदि स्तो भगवान् मंगलायतनं हरिः। तदेव लग्नौ सुदिनन्तदेव ताराबलैं चंद्रबलन्तदेव विद्याबलन्दैव बलन्तदेव लक्ष्मीपते तेन्द्रियुगौ स्मरामि। लाभस्तेषां जयस्तेषां कूतस्तेषां पराजयः येषामिन्दिवरश्यामो हृदयस्थो जनार्दनः। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवानीतिर्मतिर्मम। सर्वेष्वारब्धकार्येषु त्रयस्त्री भुवनेश्वराः देवादिशन्तु नः सिद्धिं ब्रह्मेशान जनार्दनाः। विनायकं गुरुं भानुं ब्रह्म विष्णु महेश्वरान् सरस्वतीं प्रणौम्यादौ सर्वकार्यार्थसिद्धये। ॐ श्री गणेशाम्बिकाभ्यां नमः। वंदे पशूनां पतिं वंदे सूर्यशशांकवलिनयनं वंदे मुकुंद प्रियं वंदे भक्तजनाश्रयं च वरदं वंदे शिवं शंकरं। ॐ मृत्युंजयाय रुद्राय नीलकंठाय शंभवे अमृतेशाय शर्वाय महादेवाय ते नमः। नमस्तेस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यंबकाय त्रिपुरांतकाय श्रीकाग्निकालाय कालाग्निरुद्राय नीलकंठाय मृत्युंजयाय सर्वेश्वराय सदाशिवाय श्रीमान महादेवाय नमः। ओम नमः शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनं गुरुवारुकमेव बंधनान् मृत्योर्मोक्षीयमामृतात् नागेन्द्रहाराय त्रिलोचनाय भस्मांगराय महेश्वराय नित्याय
शुद्धाय शुद्धाय दिगंबराय तस्मै नकाराय नमः शिवाय मंदाकिनी सलिल चंदन चर्चिताय नंदीश्वर प्रणतनाथ महेश्वराय मंदार पुष्य बहुपुष्य सुपूजिताय तस्मै मकाराय नमः शिवाय शिवाय गौरी वदनाब्ज वृंद सूर्याय दक्षाध्वर नाशकाय श्रीनीलकंठाय वृषध्वजाय तस्मै शिकाराय नमः शिवाय वशिष्ठ कुम्भोद्भवगौतमाय मुनीन्द्रदेवार्चित शेखराय चंद्रार्कवेश्वानर लोचनाय तस्मै वकाराय नमः शिवाय यज्ञ स्वरूपाय जटाधराय पिनाकहस्ताय सनातनाय दिव्याय देवाय दिगंबराय तस्मै यकाराय नमः शिवाय पंचाक्षरमिदं पुण्यं यः पठेत शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते श्रीगणेशाय नमः हरिः ॐ गणानन्त्वा गणपति घुं हवामहे प्रियानन्त्वा प्रियपति घुं हवामहे निधिनन्त्वा निधिपति घुं हवामहे वसो मम आहम जानि गर्भधमात्वमजासि गर्भधम् मा गायत्री त्रिष्टुप् जगत्यनुष्टुपङ्क्त्या सह बृहद्विष्णीहाककुप्सूचीभिः शम्यन्तु त्वा द्विपदा जाश्चतुःपदास्त्रिपदा जाश्च खट्पदाः विछन्दा जाश्च सछन्दाः सूचीभिः शम्यन्तु त्वा सहस्तोमाः सह छन्दस आवृतः सह प्रमा ऋखयः सप्त दैव्याः पूर्वे खां पन्था मनुदृश्य धीरा अन्वालेभिरे रथ्यो न रश्मीन्न जज्जागतो दूरमुदैति दैवन्तदु सुप्तस्य तथैवैति दूरं गमन् ज्योतिखां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीषिणो जग्ने कृण्वन्ति विदथे क्षुधीराः जदपूर्वं जक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु जत्प्रज्ञानमुत चेतो धृतिश्च जज्ज्योतिरन्तरमृतं प्रजासु जस्मान्नरुते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु जेनेदं भूतं भुवनं भविक्षत्परिगृहीतमृतेन सर्वं येन जज्ञस्तायते सप्त होता तन्मे मनः शिवसङ्कल्पमस्तु जस्मिन् ऋचः साम जज्जुङ्गुखे जस्मिन् प्रतिष्ठिता रथनाभाविवाराः जस्मिंश्चित्तकुं सर्वमोत्तं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरश्वानिव जन्मनुख्याने नीयते वेषुभिर्वाजिन इव हृत्प्रतिष्ठन् जरजिरञ्जविष्ठन् तन्मे मनः शिवसङ्कल्पमस्तु हरिः ॐ सहस्रशिरेखापुरुखः सहस्राक्षः सहस्रपात
सभूमिगुं सर्वतस्पृतवात्यतिष्ठद्दशाङ्गुलम् भूरुख एवेतगुं सर्वञ्जद्भूतं यच्च भाव्यम् भूतामृतत्वस्येषानो जदन्नेनातिरोहति एतावानस्य महिमा तु ज्यायांश्च पुरुखः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदैत् पुरुखः पादोऽस्येहाभवत् पुनः ततो विघ्वं व्यक्रामत्साशनानशने अभि ततो विराड जायत विराजो अधिपुरुखः स जातो अत्यरिच्यत पश्चाद् भूमिमथो पुरः तस्माद्यज्ञात् सर्वहुतः संवृतं पृखदाज्यम् पशुस्तांश्चगरे वायव्यारण्य ग्राम्याश्च जे तस्माद्यज्ञात् सर्वभूतरिचः सामानि जगनीरे छन्दागुंसि जगनीरे तस्माद्यजुस्तस्मादजायत तस्मादश्वा अजायन्त जे के चोभयादतः गावो ह जगनीरे तस्माद्जाता अजावयः तं जगनं बर्हिः प्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्या ऋखयश्च जे यत्पुरुखं व्यदधुः कतिधाव्यकल्पयन् मुखं किमस्यासीत् किं बाहू किमूरु पादा उच्येते ब्राह्मणोऽस्य मुखमासीद् बाहुराजन्यः कृतः ओरुतदस्य यद्वैश्यः पद्भ्यां घुंशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षघोंशेष्णोऽध्योः समवर्तत पदभ्यां भूमिर्दिशः श्रोत्रा तथा लोकान् अकल्पयन्न यत्पुरुखेण हविखा देवा जज्ञमतन्वत वसन्तोऽस्यासीदाजन् ग्रीक्म इद्मः शरद्धविः सप्तास्या सन्परिधयस्त्रीः सप्त समिधः कृताः देवाजद्यज्ञन्तन् वाना अबध्नन् पुरुखन् पशुम जज्ञेन जज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् देहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरसा च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टा विदधद्रूपमेति तन्मर्त्यस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महान्तमादित्यवर्णं तमसः परस्तात्
तमेव विदित्वा ते मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन्हतस्तुर्भुवनानि विश्वा यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातो नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन् तो देवा अग्रे तदब्रुवन् जस्त्वैवं ब्राह्मणो विद्या तस्य देवा असन्वशे श्रेश्च ते लक्ष्मीश्च पत्न्या वहो रात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तम् कृष्णन्निखाणां मम इखाण सर्वलोकम् इखाण हरिः ॐ ॐ भुः ॐ भुवः ॐ स्वाहा ॐ नमस्ते रुद्रमन्यव उतोत इखवे नमः बाहुभ्यामुदते नमः जाते रुद्रशिवतनूरघोरापापकाशिनि दयानस्तन्वाशन्तमया गिरिशन्ताभिजातशीः जामिखुं गिरिशन्तहस्तेर्विवर्जस्तवे शिवाङ्गिरित्रताङ्कुरु माहि कुंसेः पुरुखं जगत शिवेन वचसा त्वा गिरिशच्छावदामसि जथा नः सर्वमि जगद यक्ष्मघुं सुमना असत अद्य वोचदधिवक्ता प्रथमो देव्योऽभिकक अहिंश्च सर्वाञ्जं भयं सर्वाश्च जातु धान्यो धराजेः परासुव असौजस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः चेचेन गुं रुद्र अभितो दिक्षुश्रिताः सहस्रशो वेखा गुंहेड इमहे असोजो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन् नृशन् नुदहाजः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेढुखे अथो जे अस्य सत्वानो हन्तेभ्यो करन्नमः प्रमुञ्जधन्वनस्त्वमुभयोरार्त्र्योर्जम् जाश्च ते हस्त इखवः पराता भगवो वप विज्यन् धनुः कपर्दिनो विशल्यो बाणव उत अनेशन्नस्य जा इखव आभुरस्य निखङ्गधिः जाते हेतिर्मीढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणत्कु विश्वतः अथो ज इकुधिस्तवारे अस्मन्निधेहितम् अवतत्य धनुष्ट्वघुं सहस्राक्षशते खुधे
निशीर्जशल्यानां मुखाशिवो नः सुमना भव नमस्त आयुधायानातताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मानो वधेहि पितरं मोत मातरं मानः प्रियास्तन्वो रुद्ररीरिखः मानस्तो केतनये मान आयुखि मानो गोभुमानो अश्वेकुरीरिखः मानो वीरा रुद्रभामिनो बधीरि अविखमन्तः सदमित्वा वामहे हरि ओम स्वस्ति न इन्द्रो वृधश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ पयः पृथिव्यां पय ओखधिकुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मह्यम् ॐ विष्णोरराटमसि विष्णोः सप्रेस्थो विष्णोः स्यूरसि विष्णोर्ध्रुवोऽसि वैष्णवमसि विष्णवे त्वा ॐ अग्निर्देवता पातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता दित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नाति भवे भवस्व मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो तघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणो धीपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो ॐ शिवो नामासि स्वदितिस्ते पिता नमस्ते अस्तु मामाहिगुंसीः निवर्तयाम्यायुकिन्नात्याय प्रजननाय राय स्पोखाय सुप्रजास्त्वाय सुवीर्जाय ॐ विश्वानि देवसवितर्दुरितानि परासुव जद्भद्रन्दन्न आसुव द्यौः शान्तिरन्तरिक्षकुं शान्तिः पृथिवी शान्तिरापः शान्तिरोखदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वज्ञं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ॐ सर्वेखा वादेख वेदा नाघुं रसो यत्साम सर्वेखा मे वै न मे तद्वेदा नाघुं रसेनाभिखिञ्जति ॐ शान्तिः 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 सुशान्तिर्भवतु सर्वारिष्टशान्तिर्भवतु।